नमस्कारः। तत्र अद्य मम विषयः भवति पक्षता पक्षधर्मता च। तत्र मया पूर्वेषु व्याख्यानेषु एवं प्रतिपादितं यत् व्याप्तिविशिष्ट पक्षधर्मता ज्ञानजन्यं ज्ञानम् अनुमितिर्भवति। तत्र का तावद् व्याप्तिर्भवति इति विषये उक्तमासीत्, प्रतिपादितमासीत्। व्याप्तिस्वरूपनिरूपणं मया ह्यः कृतम्। इदानीं पक्षतायाः विवेचनं शिष्टमस्ति। तत्रेदम् अवगन्तव्यं यथा तावद् व्याप्तिर्ज्ञाता सति अनुमितिं प्रति कारिणी भवति, न तथा पक्षता ज्ञाता सति अनुमितिं प्रति कारणं भवति। पक्षतायाः व्याप्तेरयं भेदो विद्यते यत् व्याप्तिर्यदि ज्ञाता तदानीमेव तत्र अनुमितिर्भवति, व्याप्तेरज्ञाने अनुमितिर्न भवति। पक्षतायाः विषये तो काचित् भिन्ना स्थितिः। पक्षतायाः ज्ञानम् अपेक्षितं न भवति, अपितु पक्षता स्वरूप सति कारणं भवति। यदि तावत् पक्षता विद्यते तदा तत्र अनुमितिर्भवति। यदि तत्र पक्षता नास्ति तर्हि तत्र अनुमितिर्न भवति। तर्हि यस्य कस्यचिद् अनुमानस्य पक्षत्वं सर्वत्रापि विद्यते। अतएव यथा ज्ञेयत्वं मेयत्वं अभिधेयत्वं इत्यादिकं केवलान्वयी भवति, तयैव रीत्या पक्षत्वमपि केवलान्वयी भवति। तत्र काचित् विमतिर्नास्ति। यतो हि यस्मिन् कस्मिंश्चिद् अनुमाने सर्वस्यापि पक्षत्वं भवति, परंतु पक्षता ज्ञाता सति उपयोगिनी न भवति। पक्षतायाः ज्ञानम् अनुमित्यर्थम् आवश्यकं न भवति, परंतु पक्षतायाः सत्ता अपेक्षिता भवति। पक्षता यदि विद्यते चेत् तदानीम् अनुमितिर्भवति, नास्ति चेत् तर्हि अनुमितिर्न भवति। अतएव ज्ञाता सति पक्षता अनुमित्युपयोगिनी, अज्ञाता सति सा उपयोगिनी न भवति। तर्हि केयं पक्षता या ज्ञाता सति उपयोगिनी भवति? सन्ति मतभेदाः। तत्र प्राचीन नैयायिकास्तावदेवं ब्रुवते यत् साध्य संदेहः पक्षता भवति। कोऽभिप्रायः? अयम् अभिप्रायः यदि साध्य संदेहः अस्ति चेत् तदा अनुमितिर्भवति, साध्य संदेहो नास्ति चेत् तदा अनुमितिर्न भवति। अस्य विषये न्यायसूत्रस्य प्रथमसूत्रमेव प्रमाणतया अवगन्तुं शक्यते। यत्र प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय बाद जल्प वितंडा हित्वा भाषा छल जाति निग्रह स्थानानां निःश्रेयसाधिगमः इति सूत्रेण षोडशानां तत्त्वानां ज्ञानस्य अनुमितिं प्रति निःश्रेयसं प्रति कारणत्वं प्रतिपादितम्। तत्रापि निःश्रेयसं प्रति एतेषां ज्ञानानां कारणत्वं कथं भविष्यति इति विषये ग्रन्थकृता एव चित्रकृता एव तथा प्रतिपादनं कृतमस्ति। यतो हि प्रथमं प्रमाणम् अनन्तरं प्रमेयं तदनन्तरं संशयः समागच्छति। संशयादारभ्य निर्णयपर्यन्तम् एका प्रक्रिया प्रचलति। तथा च यदि संशयो नास्ति चेत् तर्हि निर्णयं यावत् सा प्रक्रिया बाधिता भवति। संशये सत्येव निर्णयं यावत् सा प्रक्रिया चलितुमर्हति। तर्हि प्रमाणादारभ्य निर्णयपर्यन्तं यः
ग्रंथः विद्यते, ये पदार्थाः सन्ति, यानि तत्त्वानि सन्ति, तेषां तत्त्वानां विवेचनम् एतदेव प्रतिपादयति यद् अनुमितिं प्रति अस्य कारणत्वम् अपेक्षितम्। निर्णयः नाम तत्र उक्तम् अस्ति, कस्तावद् निर्णयः, विमृश्य पक्ष प्रतिपक्षाभ्याम अर्थावधारणं निर्णयः। अर्थात पक्ष प्रतिपक्षाभ्याम विमृश्य, द्वयी यत्र विद्यते, विमृश्य नाम संदिह्य, संदेह पुरस्सरम् अर्थावधारणं यद्भवति स निर्णयः इत्युच्यते। यदि विमृश्यैव निर्णयः तर्हि निर्णयात् प्राक् संशयस्य आवश्यकता अवश्यमेव। विना संशयं निर्णयः न भवितुम् अर्हति। अतएव वात्स्यायनेन प्रथमसूत्रस्य व्याख्याने एव एवं प्रोक्तमस्ति, तत्र नानुपलब्धे न निर्णीयर्थे न्यायः प्रवर्तते किन्तु संशयिते च अनुपलब्धे अर्थेपि न्यायः न प्रवर्तते, पुनश्च निर्णीते अर्थेपि न्यायः न प्रवर्तते, किन्तु संशयिते अर्थे न्यायः प्रवर्तते। विचारः कुत्र प्रचलति? यत्र संशयः अस्ति। यत्र संशयः नास्ति तत्र विचारो न प्रचलति। तर्हि यदि वस्तु, यदि अर्थः परिचितः नास्ति, उपलब्धः नास्ति, तर्हि तत्र संदेहः न भवितुमर्हति। इति अर्थस्य कदाचित् केनचित् रूपेण उपलब्धिस्तु अपेक्षिता, उपलब्धिरावश्यकी। पुनश्च यदि निर्णयः अस्ति चेत् विचारस्य आवश्यकता नास्ति। तथा च अनुमानं कुत्र प्रवर्तते? यत्र न निर्णयः विद्यते न वा अप्रसिद्धिरस्ति। उदयनाचार्येण न्यायकुसुमाञ्जलौ एवं प्रोक्तमस्ति, न्यायचर्चेयमीशस्य मननव्यपदेशभाक्। इयं न्यायचर्चा ईशस्य मननव्यपदेशभाक् भवति। न्यायप्रक्रियानुसारं मननं नाम किमपि अन्यत् न भवति, अपितु मननं नाम न्यायचर्चा एव, अनुमानविचार एव। तर्हि अनुमानविचारः कुत्र भवति? यत्र संदेहः विद्यते। अतएव सत्येव अनुमितिर्भवति इति प्राचीनानां मतं भवति। पुनश्च ससंदेहः ज्ञातः स्यात् इति अपेक्षा नास्ति। अनुमितिर्भवति। पुनश्च किं साध्य संदेहस्य पक्षतात्वं संभवति कदाचित् केनचित् रूपेण? नव्यनैयायिकैः एष विषयः सम्यक्तया विवेचितः, सुनिपुणं निभालितः। तैरेवं चिन्तितं यत् साध्य संदेहः कथं भवितुमर्हति। यतोहि तत्र काचित् एषा प्रक्रिया स्यात्, प्रथमं साध्य संदेहः, तदनन्तरं हेतुदर्शनं, तदनन्तरं व्याप्तिस्मरणं, तदनन्तरं परामर्शः। यदि एवम् अस्ति चेत् तर्हि प्रथम क्षणे साध्य संदेहो जातः, द्वितीय क्षणे लिंग दर्शनं जातं, तृतीय क्षणे व्याप्तिस्मरणं जातं, चतुर्थे क्षणे च परामर्शः। तर्हि परामर्शोत्पत्ति काले पक्षता नास्ति, साध्य संदेहो विनष्टः। यदि साध्य संदेहः विनष्टश्चेत् तर्हि अस्यां परिस्थितौ
कया रीत्या अनुमितिः स्यात्। यतो हि साध्य संदेह रूपायाः पक्षतायाः अनुमितिं प्रति कारणत्वं स्वीकर्तव्यं मया उक्तमासीत् स्वरूपसत्याः पक्षतायाः। सा अयम् अभिप्रायः यत् संदेहः अनुमितिपूर्वकालं चेत् तदानीमेव अनुमितिर्भवितुमर्हति, यदि नास्ति चेत् तदा अनुमितिर्न भवितुमर्हति। परन्तु या काचिदपि प्रक्रिया स्वीकृता भवेत्, कस्याञ्चिदपि प्रक्रियायां नैतत् सम्भवति यत् संदेहः अनुमिति प्राक्क्षणे परामर्शकाले भवेत्। तर्हि यदि परामर्शकाले संदेहः नास्ति चेत् भविष्यति, पक्षता कथं भविष्यति? पक्षता न भवति चेत् तर्हि अनुमितिर्न भवितुमर्हति इति समस्या। एतदेव मनसि निधाय गंगेशोपाध्यायेन प्रोक्तं संदेहो न विशेषणम् अनुमिति प्राक्काले पक्षधर्मता ज्ञान व्याप्तिस्मरण विनाशात्। तथा च संदेहः अनुमितिं प्रति पक्षता न भवितुमर्हति विशेषणतया, यतो हि विशेषणं तदेव भवति विद्यमानं सद् यद् व्यावर्तकं तद् विशेषणं। तर्हि पक्षता नाम का? पक्षता नाम सा या पक्षम अपक्षेभ्यः व्यावर्तयति। पक्षता सैव या पक्षम अपक्षेभ्यः व्यावर्तयति। परंतु कथं साध्य संदेहः अपक्षेभ्यः पक्षं व्यावर्तयेत्? विद्यमानमेव न तत्, अनुमिति प्राक्षणे तद् वर्तते एव नहीं। तर्हि यदि नास्ति चेत् तर्हि कथं तत् भेदयेत्? तत् पक्षं कथं अपक्षेभ्यः व्यावर्तयेत्? तथा च इदं समागतं यत् यदि साध्य संदेहस्य पक्षत्वं तदा तादृशी पक्षता साध्य संदेह रूपा पक्षता पक्षम अपक्षात् व्यावर्तयितुं न अलम न पर्याप्तम् अस्ति। यतो हि अनुमिति प्राक्षणे सा अविद्यमान, साध्य संदेहः अविद्यमानः विनष्टः। यतो हि पक्षधर्मता ज्ञान व्याप्ति स्मरण परामर्शादिना साध्य संदेहस्य विनष्टत्वात्। यदि भवान् वदति यत् पक्षता विशेषणं न भवति, साध्य संदेहः पक्षस्य विशेषणं न भवति, अपितु उपलक्षणं भवति। उपलक्षणं किमुच्यते? अविद्यमानत्वे सति व्यावर्तकम् उपलक्षणम्। तर्हि अविद्यमानं सद्व्यावर्तकं यद् भवति तदुपलक्षणं यदा उच्यते, यथा काकवद् देवदत्तस्य गृहम् इति यदा प्रोच्यते तदा काके असत्यपि गृहं देवदत्तस्य परिचितं भवति। इदं गृहं देवदत्तस्य इति अन्योपि जानाति। प्राक्काले तत्र गृहे काकः आसीत्, इदानीं नास्ति, तदानीमपि सः अपरिचितो जनः देवदत्तस्य गृहं परिचिनोति। तथा च काकः अत्र उपलक्षणभूतः। तदेवाह किं साध्य संदेहोपि उपलक्षणतया पक्षतां
निर्वर्तयिष्यति तर्हि तदपि न भवितुमर्हति। गङ्गेशः वदति अव्यावर्तकतापत्तेः सति चैवम् अव्यावर्तकता भवेत्। अर्थात पक्षस्य अपक्षात् व्यावृत्तिर्न स्यात्। कुतो व्यावृत्तिर्न भवेत्? यतो हि संदेह विषयत्वं तु संदेह धर्मित्वं तु सर्वस्यापि वस्तुजातस्य विद्यते। यत्र कुत्रचिदपि यत्किंचिदपि ध्रियते तत्सर्वमपि कदाचित् संदेह विषयमस्तेव, संदेह धर्मी विद्यते एव। कदाचित् सर्वं नित्यं सर्वम् अनित्यं सर्वं नित्यं न वा इत्याकारक संदेह, तर्हि संदेह विषयत्वं तत्र आगतम्। तर्हि अनया रीत्या तस्य व्यावर्तकत्वं न भवितुमर्हति। यतो हि किं भवति, साध्य संदेहः पक्षता इति यः जनः प्रतिपादयति तेन किं प्रतिपादनीयम्, तस्य कः अभिप्रायः? स एवं चिन्तयति यत् यत्र साध्य निश्चयो विद्यते तत्र अनुमितिर्मा भूत्, यत्र तु साध्य निश्चयः नास्ति तत्र अनुमितिर्जायताम्। परन्तु अनया रीत्या यदा विवेच्यते, अनया रीत्या यदा साध्य संदेहस्य उपलक्षणत्वं प्रतिपद्यते तदा साध्य निश्चय दशायामपि साध्य संदेहोपलक्षितः पक्षस्तु भवत्येव। तर्हि साध्य संदेहोपलक्षितत्वात् पक्षस्य तत्र साध्य निश्चय दशायामपि अनुमित्यापत्तिः। कथम् एतद् वारणीयम् इति कश्चनापि मार्गः नैव लभ्यते। अतएव साध्य संदेहस्य पक्षतात्वं न भवितुमर्हति। गङ्गेशात् प्राक्वर्तिनः एके नव्यनैयायिकाः भवन्ति। नव्यनैयायिकाः अत एव वदामि यतो हि मणिकण्ठमिश्रस्य एकः ग्रन्थः भवति, न्यायरत्ननामा ग्रन्थः। तस्मिन् ग्रन्थे नव्यन्यायस्य बीजभूताः सिद्धान्ताः दृश्यन्ते। गङ्गेशोपाध्यायेन यद् व्याप्ते सिद्धान्तलक्षणं प्रतिपादितं तत् सिद्धान्तलक्षणं वस्तुतः मणिकण्ठमिश्रस्य विद्यते। अतएव परन्तु दौर्भाग्यवशात् मणिकण्ठमिश्रस्य यद् व्याख्यानमस्ति एकमेव व्याख्यानं तत्र लभ्यते। नृसिंहयज्वा नाम्ना विदुषा लिखितम् इदं व्याख्यानमस्ति। परन्तु सोऽपि न जानाति यत् मणिकण्ठमिश्रः गङ्गेशात् प्राक्तनः विद्यते। अतएव अनेकत्र स्थले गङ्गेशस्य मतम् अनुसृत्य गङ्गेश अयं किञ्चित् वदति अनया रीत्यापि सः प्रतिपादयति। वस्तुतस्तु मणिकण्ठमिश्रः गङ्गेशात् प्राक्तनः। तत्र एकां सूचनामपि दातुमिच्छामि भवद्भ्यः, यतो हि भवन्तः सर्वेपि शोधकार्ये रताः सन्ति। न्यायरत्ने एव मणिकण्ठमिश्रेण एका सूचना प्रदत्ता अस्ति। तत्र उक्तमस्ति अधिकं तु नयचिन्तामणौ वक्ष्यते। नयचिन्तामणौ वा न्यायचिन्तामणौ वा तत्रापि पाठान्तरस्य सम्भावना विद्यते। केचन एवं चिन्तयन्ति यत् तत् स ग्रन्थः न्यायचिन्तामणि नामा ग्रन्थः स्यात्, केचन तु एवं चिन्तयन्ति नयचिन्तामणि नामा ग्रन्थः स्यात्। परन्तु दुर्भाग्यमिदं भवति यत् नयचिन्तामणिर्वा न्यायचिन्तामणिर्वा एषः ग्रन्थः इदानीं यावत् नोपलभ्यते। कदाचित् एषापि संभावना भवति यत् ग्रन्थागारेषु पाण्डुलिपिगृहेषु तत्त्वचिन्तामणेः पाण्डुलिपिषु न्यायचिन्तामणि नामापि ग्रन्थः
तत्र वर्गीकृतः भवेत्। यतोहि द्वयोरपि विषयः नव्यन्याय एव, पुनश्च न्यायचिन्तामणि ग्रन्थोऽपि तत्त्वचिन्तामणित्वेन परिगणितः स्यात् इति संभावना अपि विद्यते। तर्हि कदाचित् यदि लभ्यते चेत् तर्हि तस्य प्रकाशनम् अत्यन्तं महत्त्वपूर्णं कार्यं भवेत्। अस्तु नाम तेन किमपि अन्यत् मतं प्रतिपादितमस्ति। स वदति अस्ति अर्थात् कुत्र अनुमितिर्जायते, कस्मिन् स्थले अनुमितिर्जायते, सावधानतया। तथा च स वदति यत्र साध्यनिश्चयः नास्ति अथ च बाधनिश्चयः नास्ति तत्र अनुमितिर्जायते। पुनश्च एका अपरापि स्थितिर्भवति यत् यत्र तावत् साधकमानमस्ति अर्थात् सिद्धिरस्ति तत्र अनुमितिर्न भवति। पुनश्च यदि तत्र प्रात्यक्षिकी सिद्धि सामग्री विद्यते तदानीमपि अनुमितिर्न भवति। अतएव साधक बाधक मानाभावः पक्षता। साधकं प्रमाणमस्ति, बाधकं वा प्रमाणमस्ति, तत्र पक्षता न भवति। यत्र तु साधकं प्रमाणमपि नास्ति बाधकं प्रमाणमपि नास्ति तत्र पक्षता भवति इति मणिकण्ठमिश्रस्य अभिप्रायः। तर्हि वस्तुतः किं भवति, अत्र साधक बाधक मानाभावः इति यदा उच्यते तत्र उभयाभावः नैव अपेक्षितः, किन्तु अन्यतराभावः अपेक्षितः। अर्थात साधक प्रमाणमपि न स्यात् बाधकं प्रमाणमपि न स्यात्। उभयाभावान्यतराभावयोरिदमन्तरं यत् यत्र उभयाभावः भवति स उभयाभावः एकसत्त्वेऽपि द्वयं नास्ति इति रीत्या प्रतीयते। अन्यतराभावस्तु तत्रैव प्रतीयते, प्रथमोऽपि नास्ति द्वितीयोऽपि नास्ति। तथा च उभयाभावस्थले यदि पश्यतु, यदि घटपटयोरुभयाभावः अपेक्षितः तर्हि घटः नास्ति पटः अस्ति चेत् तदानीमपि घटोपटोभयाभावः, घटः अस्ति पटः नास्ति तदानीमपि घटपटोभयाभावः, यदा तु घटोपि नास्ति पटोपि नास्ति तदानीमपि घटपटोभयाभावः विद्यते। कदा घटपटोभयाभावः नास्ति, यदा घटः अपि विद्यते पटः अपि विद्यते। अन्यतराभावस्य स्थितिर्भिन्ना भवति, विपरीता भवति। तथा हि यदि घटपटान्यतराभाव विषये चर्चा क्रियते तदा यदि घटः अस्ति पटः नास्ति तदानीमपि अन्यतराभावो नास्ति, अन्यतर विद्यते एव, अन्यतरा घटः विद्यते। यदि पटः अस्ति तदानीमपि अन्यतराभावो न भवति, यतोहि पटः तत्र विद्यते। यदि द्वयम् अस्ति चेत् तदानीमपि घटपटान्यतराभावः नास्ति, यतोहि अन्यतर तदानीमपि विद्यते। तर्हि कस्यां परिस्थितौ घटपटान्यतराभावः आयाति, यत्र घटोपि नास्ति पटोपि नास्ति तत्रैव घटपटान्यतराभावः आयाति। तर्हि साधक बाधक मानाभावः पक्षता इति रीत्या यदा पक्षता विविच्यते तदा प्रश्नः समायाति यद् भवान् कीदृशम् अभावम् अत्र वाञ्छति, उभयाभावं वा वाञ्छति अन्यतराभावं वा वाञ्छति। यदि भवान् अन्यतराभावं वाञ्छति चेत् तदा तर्हि यतोहि उभयाभाव विवेचने तु कश्चिदपि लाभः नास्ति, यतोहि उभयाभाव निवेशे तु यदा बाधा अस्ति तदानीमपि पक्षता भविष्यति, अस्ति तदानीमपि पक्षता भविष्यति। यतोहि कुत्रचिदपि सिद्धि बाधौ एतौ द्वौ न स्थातुमर्हतः एकदा।
तत्रापि पक्षता भविष्यति। अन्यतरा भाव एव निवेशनीयः। तत्र उच्यते यदि अन्यतरा निवेष्टुम् इष्टः तर्हि बाधकमानाभाव इति अंशस्य प्रयोजनमेव नास्ति, अंश एव पर्याप्तः। कुत इति चेत् तत्र यदि बाधक मानम् अस्ति अर्थात यदि बाधा अस्ति तदानीम् अनुमितिर्न भवति। कुतो न अनुमितिर्भवति? यतोहि तत्र तु पक्षता भवेदपि तदानीमपि अनुमितिर्न भविष्यति। कारणमिदं तत्र यतोहि तत्र बाधा विद्यते। बाधा नैयायिकानां नये हेत्वाभासः। तस्य हेत्वाभासतया तत्र पक्षता न भवितुमर्हति, तत्र अनुमितिर्न भवितुमर्हति। पक्षता स्यादपि चेत् तदानीमपि काचित् समस्या नास्ति। अतः एव गङ्गेशः एवं वदति यत् बाधकमानाभाव इत्यंशः सर्वथापि व्यर्थ एव सञ्जातः। वक्तुं शक्यते अस्तु नाम यद्देवमस्ति चेत् तर्हि साधकमानाभाव एव पक्षता भवेत्, साधक प्रमाणाभाव एव पक्षता भवतु नाम। तत्र गङ्गेशः वदति यत् यदि केवलं साधक प्रमाणाभाव एव पक्षता इत्युच्यते तर्हि नैतदपि शक्यं स्वीकर्तुम्। इदं तत्र कारणम्। साधकमानाभावस्य असत्वेपि यत्र साधकमानम् अस्ति तत्रापि अनुमितिर्भवति। अर्थात यत्र सिद्धिर्भवति तत्रापि अनुमितिर्भवति। तथा च श्रुतिवाक्यं लभ्यते आत्मावारे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। तत्र अनेन श्रुतिवाक्येन किं बोध्यते? अनेन श्रुतिवाक्येन दर्शन श्रवण मनन निदिध्यासनानाम् एक विषयत्वं बोध्यते। अर्थात एक एव विषयः विद्यते एतत् अत्र सर्वत्र। एतेषां सर्वेषामपि विषयः एक एव। आत्मावारे द्रष्टव्यः मन्तव्यो निदिध्यासितव्यः। तर्हि यदि भवता यथा प्रतिपादितं तथैव भवेत् तर्हि दर्शन श्रवणानन्तरं श्रोतव्य। तत्र वस्तुतः अत्र वाक्ये यदुक्तमस्ति आत्मावारे द्रष्टव्यः। द्रष्टव्यः नाम इदं तु उद्देश्यम्। उद्देश्यमस्ति अर्थात दर्शने संजाते कार्यं समाप्तं भवति, कार्यं परिपूर्णं भवति। पुनश्च तत्र अग्रे किमुच्यते? श्रोतव्यो मन्तव्यो निदिध्यासितव्यः। तत्र क्रमः प्रथमं श्रोतव्यं, तदनन्तरं मन्तव्यं, तदनन्तरं निदिध्यासितव्यम्। एवं कृते सति दर्शनं भवति आत्मनः। प्रथमं यदि मननं श्रवणं कृतं तर्हि अयम् अभिप्रायः समागतः यत् श्रुतिवाक्यात् आत्मतत्त्वज्ञानं सञ्जातम्। आत्मतत्त्वज्ञाने सञ्जाते अनन्तरं तदात्मतत्त्वम् अनुमातुं शक्यम्। कुतः? यतोहि भवता प्रोक्तमस्ति यत् साधकमानाभावः अपेक्षते अनुमित्यर्थम्। साधकमानं तु विद्यते, शब्दप्रमाणं तत्र विद्यते आत्मनि। यदि शब्दप्रमाणादेव आत्मनः सिद्धिः सञ्जाता तर्हि किमर्थम् अनुमित्यात्मकव्यापारः तत्र अपेक्षितः स्यात्? अतः एव यदि साधकमानाभावः पक्षता तर्हि अस्य वाक्यस्य श्रुतिवचसः भवेत्। अतः तत्र श्रुतिविरोधः समुपस्थितः भवति।
अनुभव विरोधोपि समुपस्थितः भवति। तथा हि विद्यते तावत् लोकानाम् अनुभवः। केनचित् हस्ती विद्यते, ज्ञात्वापि हस्तिनः चीत्कारं श्रुत्वा अनुमातुमपि जनः प्रभवति। पर्वते वह्निरस्ति इति श्रुत्वापि धूमं दृष्ट्वा कश्चन पर्वते वह्निमितिं कर्तुं पारयति, वह्निम् अनुमातुं पारयति। तथा च एतत् स्पष्टं भवति यत् एतेषु स्थलेषु सिद्धौ सत्यामपि अनुमितिर्जायते, अनुमितिर्भवति। च अनुभव विरोधात् यत् सिद्धौ सत्याम अनुमितिर्न भवति। अनुमितिर पक्षता संपत्तिरावश्यकी इति कथं भवेत्? अतः साधक बाधक मानाभावः पक्षता इति पक्षता स्वरूप निर्वचनमपि सम्यक् नास्ति। केचिदन्ये तावदेवं ब्रुवते यत् साधकनाभावो पक्षता नश्यता न भवति, परन्तु शिशाधैषा पक्षता। शिशाधैषा नाम अनुमातुम् इच्छा। तथा च यदि अनुमातुम् इच्छा विद्यते तदा पक्षता भवति। तदा पक्षता भवति। सिद्धि सत्त्वेपि अनुमिति सद्भावे काचित् समस्या नास्ति। हस्ती विद्यते तदा चीत्कारेण हस्तिनः अनुमानं कर्तुं शक्यते। यतो हि दत्ताधैषा विद्यते इति वक्तुं शक्यते। शिशाधैषायां सत्यां तथैव च आत्मावारे द्रष्टव्यो मंतव्यो निधिध्यासितव्यः। अत्रापि शिशाधैषा पक्षतात्वं स्वीकर्तव्यम् इति तेषां। तत्र एवम् उच्यते यत् नैतदपि शक्यते स्वीकर्तुम्। किं कारणम्? यतो हि यदि शिशाधैषायाः पक्षतात्वं स्वीक्रियते तदापि अनुभव विरोधः समुपस्थितः भवति। कथम् अनुभव विरोधः? यतो हि रात्रौ यदि कश्चन स्वपिति कक्षे स्वापकाले च घनगर्जितं श्रुत्वा उत्थितो भवति, तदा घनगर्जितेन मेघानुमानं तत्र जायते। घनगर्जितेन मेघानुमानं तत्र जायते। तर्हि घनगर्जितेन मेघानुमानं तत्र जायते इत्यस्माद्धेतोः तत्र अनुमितिर्भवति इति सर्वस्यापि अनुभवसिद्धम्। एतदपि अनुभवसिद्धमेव यत् तत्र अनुमातुम् इच्छा नास्ति। अनुमात् तदानीमेव अनुमातुम् इच्छा सत्त्वे एव एवं संभवति अनुमितिः। इच्छा तु तत्र नास्ति। तर्हि कुतः तत्र अनुमितिर्भवेत्? पक्षतायाः अभावात्। अपि पक्षता न भवितुमर्हति।
अन्ये तावत् शिशाधैषा योग्यतां पक्षताम् आहुः। ते मास्तु तत्र शिशाधैषा। अतएव घनगर्जितेन मेघानुमानस्थलेपि पक्षता संपत्तिर्भवति। परन्तु न गङ्गेशोपाध्याय स एवं वदति यत् शिशाधैषा योग्यता पक्षता न भवति निरूपणात्। योग्यता तावत् निरूपयितुमेव न शक्यते। योग्यतायाः स्वरूप निर्वचनमेव कर्तुं न शक्यते। योग्यतायाः स्वरूपम् इति प्रतिपादयितुं न शक्यते। अस्मात् कारणात् कुत्र योग्यता अस्ति कुत्र नास्ति इति निर्धारयितुं न शक्यते। अतः शिशाधैषा योग्यता अपि पक्षता न भवितुमर्हति। अतएव किम् अवशिष्टं भवति? अन्ते एवं वदति शिशाधैषा विरह विशिष्ट सिद्धभावः पक्षता। तत्रैवम् अवगन्तव्यम् अभावस्य पक्षतात्वं स्वीक्रियते। कस्या परन्तु गङ्गेशोपाध्यायेन साधकमानपदं प्रयुक्तमस्ति। सिद्धिपदं न प्रयुक्तमस्ति। व्याख्याकृद्भिः साधकमानपदस्य सिद्धिरूपः अर्थः एव गृहीतः। यज्ञपत्योपाध्यायेन अर्थद्वयं संगृहीतम्। साधकमानपदस्य अयम् अर्थः भवति सिद्धिः, सिद्धिसामग्री च। सिद्धेरपि अभावः, सामग्र्या अपि अभावस्य। यदि द्वयोः एकमपि तत्र विद्यते तर्हि तत्र पक्षता न भविष्यति। तां चर्चाम् अग्रे करिष्यामः। इदानीं तावत् प्रथमतया सिद्धिरेव साधकमानपदार्थः इति विचार्य इति अवगम्य विचारः करणीयः। तथा च एवं भवति यत् शिशाधैषा विरह विशिष्टायाः सिद्धेः अभावः पक्षता। सिद्धः पक्षता, सिद्धेः अभावः शिशाधैष्टायाः सिद्धे। केवलायाः सिद्धेरभावः पक्षता न भवति। अतएव यदा केवलायाः सिद्धेरभावः यदि अपेक्षितः स्यात् तर्हि आत्मदर्शनं दर्शनार्थं श्रवण मनन निदिध्यासनादिकं यदा आचर्यते तत्र पक्षता न भवेत्। परन्तु तत्रापि पक्षत्वम् आवश्यकम्। पक्षता तत्राप्यावश्यकी। कथं तत्र पक्षता भवति? तत्र कारणमिदं यत् सिद्धेः सत्त्वेपि विरह विशिष्टायाः सिद्धेरभावात्। तथा च एतद् अवगन्तव्यम् शिशाधैषा विरहः विशेषणम्, शिशाधैषा अभावः विशेषणम्। कस्य विशेषणं? सिद्धेः। सिद्धेः अभावः पक्षता भवति। तत्र परिस्थितयः सम्भवन्ति। एका परिस्थितिः भवितुमर्हति परामर्शकाले सिद्धिरपि स्यात्, शिशाधैषा अपि भवेत्। अपरा परिस्थितिः भवति शिशाधैषापि नास्ति,
सिद्धिरपि नास्ति। अपरा परिस्थितिर्भवितुमर्हति, शिशाधैषापि विद्यते, सिद्धिर्नास्ति। नास्ति परंतु सिद्धिरस्ति। तर्हि अत्र स्थलेषु किं भवति? केवलं यश्चतुर्थः विकल्पः तत्र अनुमितिर्न भवति। शिशाधैषा नास्ति, तदानीम् अनुमितिर्। किं कारणं तत्र? यतोहि शिशाधैषा नास्ति अर्थात विशेषणं नास्ति, विशेषणम् अस्ति, विशेषणं शिशाधैषायाः अभाव एव। तर्हि शिशाधैषा एव विशेषणं, स शिशाधैषा अभावः विशेष्यमस्ति विद्यते। तर्हि द्वयोरपि विद्यमानत्वात् शिशाधैषा विरहस्य विशेषणस्य विशेष्यस्य द्वयोरपि विद्यमानत्वात् तत्र शिशाधैषा विरह विशिष्ट सिद्धभावः अन्यत्र परिस्थितिषु तु पक्षता भवति। तथा हि परामर्शकाले यदा सिद्धिरपि अस्ति, शिशापि विद्यते, तत्र कुतः पक्षता भवति? यतो हि शिशाधैषायाः सत्वात् इदम् अवगम्यते यत् शिशाधैषा विरहः नास्ति। विरहो नास्ति नाम विशेषणं नास्ति, विशेष्यं तु विद्यते अस्ति। विशेषणस्य असत्वात् विशेषणाभाव विशिष्टाभावः भवति। तस्मात् कारणात् पक्षता संपत्ति। द्वितीया परिस्थितिर्भवति, शिशाधैषापि विद्यते, शिशाद विशेषणमस्ति, यतो हि शिशाधैषा विरह एव विशेषणं, विशेषणं विद्यते, परन्तु सिद्धिर्नास्ति, सिद्धिः विशेष्यं, तथा च लभ्यते विशेष्यं नास्ति। तथा च विशेषणमस्ति, विशेष्याभाव प्रयुक्तः विशिष्टाभावः। तृतीयः विकल्पः भवति, शिशाधैषा विद्यते परंतु सिद्धिर्नास्ति। तत्र किं भवति? शिशाधैषा अस्ति इत्यनेन इदं लभ्यते यत् शिशाधैषा विरहः अर्थात विशेषणं नास्ति इति लभ्यते, अथ च सिद्धिर्नास्ति। तर्हि द्वयमपि नास्ति, विशेषणमपि नास्ति इति उभयाभाव प्रयुक्तः विशिष्टाभावः। तथा च अन्त्या किमायाति यत्, तथा च उदाहरणानि अवगन्तुं शक्यानि यद् यानि उदाहरणानि प्रदत्तानि सन्ति। सर्वत्रापि स्थले सिद्धभावः संपन्नः भवति, तस्मात् पक्षता संपद्यते। तथा हि यत्र तावत् कश्चन शब्द प्रमाणेन हस्ति अत्र विद्यते इति अवगम्य चीत्कारं श्रुत्वा हस्तिनम् अनुमाति, यतो हि तत्रापि पक्षता संपत्तिरस्ति, सिद्धिसत्त्वेपि शिशाधैषायाः विद्यमानत्वात्। तर्हि शिशाधैषा तत्र संपन्नः भवति।
तत्रापि यत्र आत्मावारे द्रष्टव्य श्रोतव्यो मंतव्यो निदिध्यासितव्यः इति अनुमानस्थलेपि इति प्रयोगस्थलेपि शिष्याधैषा संपद्यते। अत वाचस्पतिवचनयोरपि विरोधः न भवति। वाचस्पतिना तत्र प्रोक्तं वाक्यद्वयम्। एकं वाक्यं भवति न हि करिनिदृष्टे चीत्कारेण तमनुनिमिते अनुमातारः। अन्यत्र सः एवमपि वदति यत् अनुमानमपि भवति। तथा च शिशाधैषा नास्ति तदा चीत्कारेण हस्तिनं कश्चन नैव अनुमिनोति। परन्तु यदा तु शिशाधैषा नास्ति तदानीं अनुमितिर्न भवति सिद्धिसत्त्वे। तथा च सिद्धिसत्त्वे अनुमितिः भवति न भवति। शिशाधैषा सत्त्वे अर्थात सिद्धिसत्त्वे यदि शिशाधैषा अस्ति तदानीमेव अनुमितिर्भवति। सिद्धिसत्त्वे यदि शिशाधैषा नास्ति तदा अनुमितिर्न भवति। तर्हि एतादृश्याः पक्षतायाः अपेक्षिता पक्षतायाः संपत्तिः परन्तु एतद् अवगन्तव्यं यत् इदं पक्षतायाः स्वरूपं भवति। अतएव एषा पक्षता कुत्र विद्यते कुत्र न विद्यते इति विवेचनं क्रियते। पक्षता लक्षणं इति वस्तु भवति, परन्तु वस्तुतः इदं पक्षतायाः लक्षणं न भवति, पक्षतायाः। अतएव अस्य समन्वयः कुत्र एषा पक्षता विद्यते कुत्र नास्ति इति विवेच्यते। कस्मिन् पक्षे पक्षता कुत्र नास्ति इति विविच्यते। तथा च वस्तुतः इदं पक्षता पक्षस्य लक्षणं भवति। अतएव तत्र कारिकावल्यां शिशाधैषया शून्या सिद्धिर्यत्र न विद्यते सपक्षस्तत्र वृत्तित्व ज्ञानादनुमितिर्भवेत्। तर्हि तत्र पक्षस्य लक्षणं प्रतिपाद्यते। पक्षस्य लक्षणं नाम पक्षतायाः स्वरूपं। या पक्षता सैव पक्षस्य लक्षणं। धैषया शून्या सिद्धिर्यत्र न विद्यते स पक्षः तत्र वृत्तित्व ज्ञानादनुमितिर्भवेत्। तत्र अर्थात पक्षे वृत्तित्व ज्ञानात् पुनः पक्षे हेतोः वृत्तित्व ज्ञानात् अनुमितिर्भवति। अर्थात पक्ष वृत्तित्वं हेतौ यदा ज्ञायते तदा तेन अनुमितिर्भवति। इयमेव उच्यते पक्षधर्मता। प्रोच्यते तत्र उच्यते धर्म एव धर्मता। पक्षधर्म एव पक्षधर्मता। तर्हि पक्षधर्मता ज्ञानात् धर्मता ज्ञानं नाम पक्षवृत्तित्व ज्ञानं। तर्हि हेतोः पक्षवृत्तित्वं तत्र अनुमित्यर्थं अपेक्षितं भवति। तच्च हेतोः पक्षवृत्तित्व ज्ञानम् उभयथा तत्र संभवति। यथा प्रथममपि मया प्रतिपादितमासीत्। एक रहति पक्ष विशेष्यकं ज्ञानम्, अपरं हेतु विशेष्यकं ज्ञानम्। तथा च कदाचित् एवं ज्ञानं भवितुमर्हति पर्वतः धूमवान् इति, कदाचित् तु पर्वते धूम इति ज्ञानम्। द्वयि गतिः सम्भवति, तदनुसारमेव अनुमितिर्भवति। पक्ष विषये पक्षधर्मता विषये एतत् सर्वं तत्र विविच्यते। इदं तावदन्यदपि अवगन्तव्यम्। विचारं कुर्वन्ति
तथैव बौद्धैरपि दार्शनिकैः पक्षता विषये विचारः कृतः विद्यते। तेपि धर्मकीर्तिनापि न्यायबिन्दु प्रकरणे पक्षता विषयकः विचारः प्रतिपादितः। तत्र तु सः बाधाभावमपि अनिराकृतः, तत्र पदम् आयाति अनिराकृतः, यस्तावद् अनिराकृतः स पक्षः तत्र अनुमितिर्भवति, यस्तावद् निराकृतः तत्र एवं समायाति यथा मणिकण्ठमिश्रेण प्रोक्तमासीत् साधक बाधक मानाभावः पक्षता। तर्हि साधक बाधक मानाभावः पक्षता इति यत् प्रोक्तमासीत् तत्र बाधक मानाभावांशः तत्र पक्षता निरूपणे तत्र आयाति। अतएव बौद्धानां नये बाधस्य हेत्वाभासता न भवति, अपितु बाधकाले तत्र पक्षतायाः अभावादेव अनुमितिर्न जायते। तत्र तेषां नये हेत्वाभासास्तावद् हेतुदोषा एव। बाधस्य तु कदाचिदपि हेतुदोषत्वं नास्ति, तथैव हेतुदोषत्वं नास्ति ते वदन्ति यथा सिद्धेः हेतुदोषत्वं नास्ति। यदि कुत्रचित् साध्यस्य सिद्धिर्विद्यते तर्हि नायं हेतुदोषः। अतएव सिद्धिसत्त्वेपि हेतुः असद्धेतुरिति नोच्यते नैयायिकैरपि। ते वदन्ति अतएव यदि कुत्रचित् स्थले साध्याभावस्य सिद्धिर्विद्यते तर्हि अयमपि वस्तुतः हेतुदोषो न भवति, अपितु अयं तावत् पक्ष एव नास्ति, अपक्षे अनुमिति करणाय भवान् प्रवृत्तः, अतएव तत्र अनुमितिर्न जायते। अस्मिन् विषये मया पूर्वमेव संकेतितम् आसीत् यज्ञपत्युपाध्यायमतम्। यज्ञपत्युपाध्यायैस्तावदेवम् उच्यते यत् यथा सिद्धिसत्त्वे अनुमितिर्न जायते तथैव प्रत्यक्षात्मिकायां सामग्र्यां सत्यामपि अनुमितिर्न जायते। तर्हि साधक मानाभावः पक्षता इत्यस्य अर्थः अयं भवति यत् सिद्धि प्रत्यक्ष सामग्र्यन्यतरा भावः पक्षता। अन्यतरा भावस्य पक्षत्वं सः प्रतिपादयति। यदि द्वयोः एकमपि अस्ति चेत् तदा तत्र पक्षता न भवति। यदि द्वयोरन्यतरस्य अभावः विद्यते, अन्यतरद् यत्र नास्ति तर्हि तत्र पक्षत्वं भवति। अतएव तर्हि किम् अन्तरं समायाति? तत्र इदमन्तरं यत् पश्यतु, यदि कश्चित् गच्छति मंदान्धकारे गच्छता जनेन यदा कश्चन उपलब्धः, प्रथमं संदेहः संजातः कोऽयं पुरुषो वा स्थाणुर्वा। अनन्तरकालं तस्य इदं ज्ञानं संजातं यत् अयं करचरणादिमान् हस्ते अपि विद्यते, अस्य चरणे अपि विद्यते। तर्हि करचरणादिमान् अयं जनः अयम् इदं भवति, अयं पुरोवस्थितः विद्यते, तर्हि एवं निश्चयः संजातः। तर्हि पुरुषत्व व्याप्य करादिमान् अयम् इत्याकारक निश्चयः संजातः। यदा तावत् पुरुषत्व व्याप्य करादिमान् अयम् इत्याकारक निश्चयः संजातः, तादृश निश्चयानन्तरं किं भवति? तत्र नैयायिकाः एवं ब्रुवते यत् एतादृश निश्चयानन्तरं तस्य जनस्य अनुमितिर्न जायते, किन्तु प्रत्यक्षमेव जायते। सः अयं पुरुषः इति ज्ञानं तु तदनन्तरं जायते, अत्र नास्ति संदेहः। परन्तु विवादः अत्र विद्यते, अयं पुरुषः इति जायमानः निश्चयः किं प्रात्यक्षिको वा आनुमानिको वा? तर्हि कुत एतत् निर्धारणीयम्?
कुत एतन् निर्धारणीयं यत् कश्चित् निश्चयः आनुमानिको वा भवति प्रात्यक्षिको वा भवति। नैयायिकानां तावत् एषः सिद्धान्तः अस्ति यत् यथानुव्यवसायम् एतत् निर्धारणीयम्, तथा च तत्र अनुव्यवसायो भवति। पुरुषमहं पश्यामि तर्हि पुरुषमहं साक्षात् करोमि इति अनुव्यवसाय बलात् अयं पुरुषः इति ज्ञानं प्रत्यक्षमेव न तु अनुमितिः इति निर्धारणीयम्। तर्हि कथम् एतत् स्यात्? तत्र पश्यतु, अयं पुरुषः इति निश्चयात् प्राक् एकं ज्ञानं सञ्जातं, पुरुषत्व व्याप्य करचरणादिमान् अयम्। तर्हि पुरुषत्व व्याप्य करचरणादिमान् अयम् इति ज्ञानं यत् सञ्जातं तज्ज्ञानं परामर्श रूपमपि भवति, विशेष दर्शनमपि प्रोच्यते। विशेष दर्शनं प्रत्यक्षं प्रति कारणं भवति, परामर्शः अनुमितिं प्रति कारणं भवति। तर्हि तत्र का भवेत्? अनुमितिर्वा जायेत प्रत्यक्षं वा जायेत। अनुभवानुरोधात् तत्र प्रत्यक्षमेव भवति इति निर्धारणीयम्। तर्हि प्रत्यक्षमेव कुतो भवति इति निर्धारणीयम्, तत्र किमपि कारणं स्यात्। तत्र वदति यज्ञपत्युपाध्यायः यत् तत्र अनुमितिर्न जायते पक्षताया अभावात्। पक्षता नास्ति। कुतो नास्ति पक्षता? तत्र कारणमिदं यत् तत्र सिद्धिस्तु नास्ति सिषाधैषा विरह विशिष्टा, परन्तु सिषाधैषा विरह विशिष्टा सिद्धिर्यद्यपि नास्ति, परन्तु सिषाधैषा विरह विशिष्टा सिद्धि सामग्री तत्र विद्यते। अर्थात अनुमित सा विरह विशिष्टा सिद्धि सामग्री प्रत्यक्ष सामग्री तत्र विद्यते। अतएव सिषाधैषा विरह विशिष्ट साधकमाना भाव रूपायाः पक्षतायाः तत्र असत्वात् तत्र अनुमितिर्न जायते, किन्तु प्रत्यक्षमेव जायते। अन्ये तावदेवं वदन्ति यद् एवं नास्ति, पक्षता तत्र विद्यते, परन्तु प्रत्यक्षानुमित्योः कश्चन प्रतिबद्ध प्रतिबंधक भावः स्वीकरणीयः। समान विषयक प्रत्यक्ष सामग्री तावत् समान विषयक प्रत्यक्षातिरिक्त ज्ञानं प्रति प्रतिबंधिका भवति। अर्थात समान विषयिणी प्रत्यक्ष सामग्री विद्यते, पुनश्च समान विषयक अनुमिति सामग्री वा स्यात्, शाब्दबोध सामग्री वा स्यात्, काचिदपि सामग्री भवेत्, तदानीं केवलं प्रत्यक्षं जायते, न तु अनुमितिः न वा शाब्दबोधः। अतएव तत्र पक्षता सत्वेपि प्रतिबंधकांतर सत्वात् अनुमितिर्न जायते। तर्हि प्रतिबंधकांतरं तत्र स्वीकर्तव्यं, तदपेक्षया पक्षता या अभावादेव अनुमितिर्न जायते इति कुतो न स्वीक्रियते? तत्र अन्ये नैयायिकाः एवं वदन्ति, भो तत्र सन्ति बहूनि अन्यान्यपि तथा वस्तूनि सन्ति यानि प्रतिबंधकानि भवन्ति। यथा कामिनी जिज्ञासा ज्ञानमात्रे प्रतिबंधिका भवति, तर्हि कामिनी जिज्ञासा ज्ञानमात्रे प्रतिबंधिका भवति, परन्तु कामिनी जिज्ञासायाः अभावः पक्षता कुक्षौ नान्तर्भवति। अतएव तत्र पक्षता विद्यते, परन्तु प्रतिबंधकान्तरसत्वात् तत्र अनुमितिर्न जायते इति स्वीकर्तव्यम्। तथा च अनया दिशा न्याय दर्शनानुसारिणी या प्रक्रिया भवति, पक्षतायाः पक्षधर्मतायाश्च, तदेतत् अस्मिन् व्याख्याने मया प्रतिपादितम्। पूर्वमेव एवं प्रोक्तमासीत्, व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं भवति परामर्शः, परामर्शे सति अनुमितिर्जायते। तर्हि पक्षता यत्र विद्यते, यदि तत्र तस्मिन् पक्षे यदि हेतुनः विद्यमानता ज्ञाता अस्ति चेत् तदा तत्र अनुमितिर्भवति। तथा च व्याप्ति विशिष्ट पक्षधर्मता ज्ञानजन्यं ज्ञानम् अनुमितिः
इति लक्षणमपि सम्यक्तया समन्वितं भवति। अत्रैव विरमामि।